श्रीशम्भोऽस्तु ते। नमामि शम्भो पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं क्षरमाक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्याभयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सत्सद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोपा सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवोया। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमिद्यं उमाधवं देववरं नमामि। नाम्यजादीशपुरन्दरादिसुरासुरेरचितपादपद्मम् नमामि देवी मुखवादनानामीक्षार्थमक्षीर्त्रितयं ययेच्छत्। पञ्चामृतैर्गन्धसुधूपदीपै विचित्रपुष्पे विविधैश्च मन्त्रे अन्नाप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि। इति श्रीब्रह्ममहापुराणे शम्भुस्तुति सम्पूर्णम्। आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक, सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा। धन्यवाद।